नमस्ते प्रिय प्रेक्षकाः। तमिळ्नाडु राज्ये विदुरनगर मण्डले कट्टनार पट्टीरि ग्रामे स्फोटननिर्माणशालायां सञ्जाते विस्फोटने 33 जनाः मृताः, 6 जनाः मारिताश्च। रक्षाप्रवर्तनाभ्यन्तरे पुनः अपि स्फोटनं सम्भाव्य अग्निशमनसेनाङ्गः 3 सन्नद्धप्रवर्तकाश्च क्षताः अभवन् च। वनजा फायरवर्क्स इति निजीय स्फोटननिर्माणशालायामेव विस्फोटनम् अजायत। अत्यन्तं वीर्ययुक्तानां रासवस्तूनां साहाय्येन निर्मिताः क्रगजाः एव स्फोटने कारणभूताः आसन्। दशाधिकम् अट्टासहितप्रासादस्य 4 अट्टाः सम्पूर्णतया विशीर्णाः आसन्। निर्माणशालास्वामी मुत्तुरामन् तिरोभूतः च आसीत्। दुरन्तेऽस्मिन् राष्ट्रपति, प्रधानमन्त्री, तमिळ्नाडु राज्यमुख्यमन्त्री च स्वेषाम् अनुशोचनानि न्यवेदयन्। बङ्ग्लादेश् तमिळ्नाडु राज्ययोः विधानसभानिर्वाचनसमये सम्पत्स्यमाने अवसरे प्रधानमन्त्री श्री नरेन्द्र मोदी दूरदर्शनद्वारा वनिता संवरणविषये विपक्षं विरुद्ध्य कृतभाषणानि अतीव गौरवतराणि, निर्वाचननियमलङ्घनम् इति च विपक्षनेतारः अभिप्रयन्ति। अधिकारपदवीम् आरूढवन्तः नेतारः औद्योगिकमाध्यमसंविधानः दुरुपयोगं कुर्वन्ति इति गौरवतर विषयः निर्वाचनसङ्घस्य पुरतः विपक्षनेतारः आवेदनं कृतवन्तः अस्ति। प्रधानमन्त्रिणः भाषणं नियमलङ्घनम् इति प्रस्ताव्य सर्वोच्चन्यायालयस्य अभिभाषकौ श्री कपिल सिबल, श्री कालीश्वरं राजा महोदयौ च न्यवेदयताम्। धन्यवादः।